जय माँ कुलदेवी। गणपति संकटों के विनाशक और कुल की रक्षा करने वाले प्रथम पूज्य देवता हैं, जिनके नाम मात्र से रोग, कर्ज और ग्रह दोष नष्ट हो जाते हैं। आज इस पावन गणेश चतुर्थी पर प्रस्तुत है गणपति कुल रक्षा स्तोत्र, जो हर परिवार को विघ्नों से बचाता है, घर में सुख समृद्धि लाता है और कुल की रक्षा करता है। श्रद्धा से इसे सुने और अपने जीवन में मंगलमय परिवर्तन अनुभव करें। श्री गणपति कुल रक्षा स्तोत्रम्। शुक्लवर्णं चतुर्बाहुं नागयज्ञोपवीतिनं विघ्नराजं महाशान्तं वन्दे कुलविनाशकम्। एकदन्तं महाशूरं लम्बोदर महाबलं कुलपापनिवाराय सदा स्मरामि सिद्धिदं। मूषकवाहनं नित्यं मोदकप्रियमेव च कुलदोषहरं देवं प्रणमामि गणाधिपं। विघ्नान् दारिद्र्यरूपाश्च रोगशोकसमन्वितान् नाशयत्येष सततं गणेशः कुलपालकः। यत्र गृहे गणेशस्य नामस्मरणमात्रतः तत्र नश्यन्ति सर्वेऽपि ग्रहपीडाश्च दुष्कृताः। विद्यावित्तसमृद्धिश्च आरोग्यं सुखमेव च लभ्यते कुलसंरक्षे गणनाथ प्रसादतः। गौरीपुत्रं महादेवं स्नेहसिन्धुं दयानिधिं कुलविघ्नविनाशाय नत्वा शान्तिं प्रयच्छ मे। राजकार्यविजयं नित्यं व्यापारस्य च वर्धनं गृहशान्तिं च सौभाग्यं ददाति गणनायकः। स्तोत्रं पठति यो भक्त्या गणेशं भावयन् नृणां कुलरक्षा सदा तस्य भवेद्भूतिषु सर्वदा। शुक्लवर्णं चतुर्बाहुं नागयज्ञोपवीतिनं विघ्नराजं महाशान्तं वन्दे कुलविनाशकम्। एकदन्तं महाशूरं लम्बोदर महाबलं कुलपापनिवाराय सदा स्मरामि सिद्धिदं। मूषकवाहनं नित्यं मोदकप्रियमेव च कुलदोषहरं देवं प्रणमामि गणाधिपं। विघ्नान् दारिद्र्यरूपाश्च रोगशोकसमन्वितान् नाशयत्येष सततं गणेशः कुलपालकः। यत्र गृहे गणेशस्य नामस्मरणमात्रतः तत्र नश्यन्ति सर्वेऽपि ग्रहपीडाश्च दुष्कृताः। विद्यावित्तसमृद्धिश्च आरोग्यं सुखमेव च लभ्यते कुलसंरक्षे गणनाथ प्रसादतः। गौरीपुत्रं महादेवं स्नेहसिन्धुं दयानिधिं कुलविघ्नविनाशाय नत्वा शान्तिं प्रयच्छ मे। राजकार्यविजयं नित्यं व्यापारस्य च वर्धनं गृहशान्तिं च सौभाग्यं ददाति गणनायकः। स्तोत्रं पठति यो भक्त्या गणेशं भावयन् नृणां कुलरक्षा सदा तस्य भवेद्भूतिषु सर्वदा। शुक्लवर्णं चतुर्बाहुं नागयज्ञोपवीतिनं विघ्नराजं महाशान्तं वन्दे कुलविनाशकम्। एकदन्तं महाशूरं लम्बोदर महाबलं कुलपापनिवाराय सदा स्मरामि सिद्धिदं। मूषकवाहनं नित्यं मोदकप्रियमेव च कुलदोषहरं देवं। प्रणमामि गणाधिपं। विघ्नान् दारिद्र्यरूपाश्च रोगशोकसमन्वितान् नाशयत्येष सततं गणेशः कुलपालकः। यत्र गृहे गणेशस्य नामस्मरणमात्रतः तत्र नश्यन्ति सर्वेऽपि ग्रहपीडाश्च दुष्कृताः। विद्यावित्तसमृद्धिश्च आरोग्यं सुखमेव च लभ्यते कुलसंरक्षे गणनाथ प्रसादतः। गौरीपुत्रं महादेवं स्नेहसिन्धुं दयानिधिं कुलविघ्नविनाशाय नत्वा शान्तिं प्रयच्छ मे। राजकार्यविजयं नित्यं व्यापारस्य च वर्धनं गृहशान्तिं च सौभाग्यं ददाति गणनायकः। स्तोत्रं पठति यो भक्त्या गणेशं भावयन् नृणां कुलरक्षा सदा तस्य भवेद्भूतिषु सर्वदा। शुक्लवर्णं चतुर्बाहुं नागयज्ञोपवीतिनं विघ्नराजं महाशान्तं वन्दे कुलविनाशकम्। एकदन्तं महाशूरं लम्बोदरमहाबलं कुलपापनिवाराय सदा स्मरामि सिद्धिदं। मूषकवाहनं नित्यं मोदकप्रियमेव च कुलदोषहरं देवं प्रणमामि गणाधिपं। विघ्नान् दारिद्र्यरूपाश्च रोगशोकसमन्वितान् नाशयत्येष सततं गणेशः कुलपालकः। यत्र गृहे गणेशस्य नामस्मरणमात्रतः तत्र नश्यन्ति सर्वेऽपि ग्रहपीडाश्च दुष्कृताः। विद्यावित्तसमृद्धिश्च आरोग्यं सुखमेव च लभ्यते कुलसंरक्षे गणनाथ प्रसादतः। गौरीपुत्रं महादेवं स्नेहसिन्धुं दयानिधिं कुलविघ्नविनाशाय नत्वा शान्तिं प्रयच्छ मे। राजकार्यविजयं नित्यं व्यापारस्य च वर्धनं गृहशान्तिं च सौभाग्यं ददाति गणनायकः। स्तोत्रं पठति यो भक्त्या गणेशं भावयन् नृणां कुलरक्षा सदा तस्य भवेद्भूतिषु सर्वदा। शुक्लवर्णं चतुर्बाहुं नागयज्ञोपवीतिनं विघ्नराजं महाशान्तं वन्दे कुलविनाशकम्। एकदन्तं महाशूरं लम्बोदरमहाबलं कुलपापनिवाराय सदा स्मरामि सिद्धिदं। मूषकवाहनं नित्यं मोदकप्रियमेव च कुलदोषहरं देवं प्रणमामि गणाधिपं। विघ्नान् दारिद्र्यरूपाश्च रोगशोकसमन्वितान् नाशयत्येष सततं गणेशः कुलपालकः। यत्र गृहे गणेशस्य नामस्मरणमात्रतः तत्र नश्यन्ति सर्वेऽपि ग्रहपीडाश्च दुष्कृताः। विद्यावित्तसमृद्धिश्च आरोग्यं सुखमेव च लभ्यते कुलसंरक्षे गणनाथ प्रसादतः। गौरीपुत्रं महादेवं स्नेहसिन्धुं दयानिधिं कुलविघ्नविनाशाय नत्वा शान्तिं प्रयच्छ मे। राजकार्यविजयं नित्यं व्यापारस्य च वर्धनं गृहशान्तिं च सौभाग्यं ददाति गणनायकः। स्तोत्रं पठति यो भक्त्या गणेशं भावयन् नृणां कुलरक्षा सदा तस्य भवेद्भूतिषु सर्वदा। शुक्लवर्णं चतुर्बाहुं नागयज्ञोपवीतिनं विघ्नराजं महाशान्तं वन्दे कुलविनाशकम्। एकदन्तं महाशूरं लम्बोदर महाबलं कुलपापनिवाराय सदा स्मरामि सिद्धिदं। मूषकवाहनं नित्यं मोदकप्रियमेव च कुलदोषहरं देवं प्रणमामि गणाधिपं। विघ्नान् दारिद्र्यरूपाश्च रोगशोकसमन्वितान् नाशयत्येष सततं गणेशः कुलपालकः। यत्र गृहे गणेशस्य नामस्मरणमात्रतः तत्र नश्यन्ति सर्वेऽपि ग्रहपीडाश्च दुष्कृताः। विद्यावित्तसमृद्धिश्च आरोग्यं सुखमेव च लभ्यते कुलसंरक्षे गणनाथ प्रसादतः। गौरीपुत्रं महादेवं स्नेहसिन्धुं दयानिधिं कुलविघ्नविनाशाय नत्वा शान्तिं प्रयच्छ मे। राजकार्यविजयं नित्यं व्यापारस्य च वर्धनं गृहशान्तिं च सौभाग्यं ददाति गणनायकः। स्तोत्रं पठति यो भक्त्या गणेशं भावयन् नृणां कुलरक्षा सदा तस्य भवेद्भूतिषु सर्वदा। शुक्लवर्णं चतुर्बाहुं नागयज्ञोपवीतिनं विघ्नराजं महाशान्तं वन्दे कुलविनाशकम्। एकदन्तं महाशूरं लम्बोदर महाबलं कुलपापनिवाराय सदा स्मरामि सिद्धिदं। मूषकवाहनं नित्यं मोदकप्रियमेव च कुलदोषहरं देवं प्रणमामि गणाधिपं। विघ्नान् दारिद्र्यरूपाश्च रोगशोकसमन्वितान् नाशयत्येष सततं गणेशः कुलपालकः। यत्र गृहे गणेशस्य नामस्मरणमात्रतः तत्र नश्यन्ति सर्वेऽपि ग्रहपीडाश्च दुष्कृताः। विद्यावित्तसमृद्धिश्च आरोग्यं सुखमेव च लभ्यते कुलसंरक्षे गणनाथ प्रसादतः। गौरीपुत्रं महादेवं स्नेहसिन्धुं दयानिधिं कुलविघ्नविनाशाय नत्वा शान्तिं प्रयच्छ मे। राजकार्यविजयं नित्यं व्यापारस्य च वर्धनं गृहशान्तिं च सौभाग्यं ददाति गणनायकः। स्तोत्रं पठति यो भक्त्या गणेशं भावयन् नृणां कुलरक्षा सदा तस्य भवेद्भूतिषु सर्वदा। शुक्लवर्णं चतुर्बाहुं नागयज्ञोपवीतिनं विघ्नराजं महाशान्तं वन्दे कुलविनाशकम्। एकदन्तं महाशूरं लम्बोदर महाबलं कुलपापनिवाराय सदा स्मरामि सिद्धिदं। मूषकवाहनं नित्यं मोदकप्रियमेव च कुलदोषहरं देवं प्रणमामि गणाधिपं। विघ्नान् दारिद्र्यरूपाश्च रोगशोकसमन्वितान् नाशयत्येष सततं गणेशः कुलपालकः। यत्र गृहे गणेशस्य नामस्मरणमात्रतः तत्र नश्यन्ति सर्वेऽपि ग्रहपीडाश्च दुष्कृताः। विद्यावित्तसमृद्धिश्च आरोग्यं सुखमेव च लभ्यते कुलसंरक्षे गणनाथ प्रसादतः। गौरीपुत्रं महादेवं। स्नेहसिन्धुं दयानिधिं कुलविघ्नविनाशाय नत्वा शान्तिं प्रयच्छ मे। राजकार्यविजयं नित्यं व्यापारस्य च वर्धनं गृहशान्तिं च सौभाग्यं ददाति गणनायकः। स्तोत्रं पठति यो भक्त्या गणेशं भावयन् नृणां कुलरक्षा सदा तस्य भवेद्भूतिषु सर्वदा। शुक्लवर्णं चतुर्बाहुं नागयज्ञोपवीतिनं विघ्नराजं महाशान्तं वन्दे कुलविनाशकम्। एकदन्तं महाशूरं लम्बोदरमहाबलं कुलपापनिवाराय सदा स्मरामि सिद्धिदं। मूषकवाहनं नित्यं मोदकप्रियमेव च कुलदोषहरं देवं प्रणमामि गणाधिपं। विघ्नान् दारिद्र्यरूपाश्च रोगशोकसमन्वितान् नाशयत्येष सततं गणेशः कुलपालकः। यत्र गृहे गणेशस्य नामस्मरणमात्रतः तत्र नश्यन्ति सर्वेऽपि ग्रहपीडाश्च दुष्कृताः। विद्यावित्तसमृद्धिश्च आरोग्यं सुखमेव च लभ्यते कुलसंरक्षे गणनाथ प्रसादतः। गौरीपुत्रं महादेवं स्नेहसिन्धुं दयानिधिं कुलविघ्नविनाशाय नत्वा शान्तिं प्रयच्छ मे। राजकार्यविजयं नित्यं व्यापारस्य च वर्धनं गृहशान्तिं च सौभाग्यं ददाति गणनायकः। स्तोत्रं पठति यो भक्त्या गणेशं भावयन् नृणां कुलरक्षा सदा तस्य भवेद्भूतिषु सर्वदा। शुक्लवर्णं चतुर्बाहुं नागयज्ञोपवीतिनं विघ्नराजं महाशान्तं वन्दे कुलविनाशकम्। एकदन्तं महाशूरं लम्बोदरमहाबलं कुलपापनिवाराय सदा स्मरामि सिद्धिदं। मूषकवाहनं नित्यं मोदकप्रियमेव च कुलदोषहरं देवं प्रणमामि गणाधिपं। विघ्नान् दारिद्र्यरूपाश्च रोगशोकसमन्वितान् नाशयत्येष सततं गणेशः कुलपालकः। यत्र गृहे गणेशस्य नामस्मरणमात्रतः तत्र नश्यन्ति सर्वेऽपि ग्रहपीडाश्च दुष्कृताः। विद्यावित्तसमृद्धिश्च आरोग्यं सुखमेव च लभ्यते कुलसंरक्षे गणनाथ प्रसादतः। गौरीपुत्रं महादेवं स्नेहसिन्धुं दयानिधिं कुलविघ्नविनाशाय नत्वा शान्तिं प्रयच्छ मे। राजकार्यविजयं नित्यं व्यापारस्य च वर्धनं गृहशान्तिं च सौभाग्यं ददाति गणनायकः। स्तोत्रं पठति यो भक्त्या गणेशं भावयन् नृणां कुलरक्षा सदा तस्य भवेद्भूतिषु सर्वदा। शुक्लवर्णं चतुर्बाहुं नागयज्ञोपवीतिनं विघ्नराजं महाशान्तं वन्दे कुलविनाशकम्। एकदन्तं महाशूरं लम्बोदरमहाबलं कुलपापनिवाराय सदा स्मरामि सिद्धिदं। मूषकवाहनं नित्यं मोदकप्रियमेव च कुलदोषहरं देवं प्रणमामि गणाधिपं। विघ्नान् दारिद्र्यरूपाश्च रोगशोकसमन्वितान् नाशयत्येष सततं गणेशः कुलपालकः। यत्र गृहे गणेशस्य नामस्मरणमात्रतः तत्र नश्यन्ति सर्वेऽपि ग्रहपीडाश्च दुष्कृताः। विद्यावित्तसमृद्धिश्च आरोग्यं सुखमेव च लभ्यते कुलसंरक्षे गणनाथ प्रसादतः। गौरीपुत्रं महादेवं स्नेहसिन्धुं दयानिधिं कुलविघ्नविनाशाय नत्वा शान्तिं प्रयच्छ मे। राजकार्यविजयं नित्यं व्यापारस्य च वर्धनं गृहशान्तिं च सौभाग्यं ददाति गणनायकः। स्तोत्रं पठति यो भक्त्या गणेशं भावयन् नृणां कुलरक्षा सदा तस्य भवेद्भूतिषु सर्वदा। श्री गणपति कुलरक्षा स्तोत्रं श्री गणेशार्पणमस्तु। ॐ गं गणपतये नमः।